श्रीकामाक्षीविलासं स्वामिपुष्करिणी तीर्थं पूर्वसिन्धुः पिनाकिनी शिलाह्रदश्चतुर्मध्यं यावत्तुण्डीरमण्डलं मध्ये तुण्डीरभूवृत्तं कम्पा वेगवती द्वयोः तयोर्मध्यं कामकोष्ठं कामाक्षी तत्र वर्तते स एव विग्रहो देव्या मूलभूतोद्रिराड्भुवः नान्योऽस्ति विग्रहो देव्या काञ्च्यां तन्मूलविग्रहः जगत्कामकलाकारं कलाकारं, कलाकारं नाभिस्थानं भुवः परं पदपद्मस्य कामाक्षा महापीठमुपास्महे कामकोटिस्मृतः सोऽयं कारणादेव चिन्नपः यत्र कामकृतो धर्मो जन्तुना येन केन वा सकृत्वापि सुधर्माणां फलं फलति कोटिसः यो जपेत् कामकोष्ठेऽस्मिन् मन्त्रमिष्टात्थदैवतं कोटिवर्णफलेनैव मुक्तिलोकं स गच्छति योऽ वसेत् कामकोष्ठेऽस्मिन् क्षणार्थं वा काम तदर्थकं मुच्यते सर्वपापेभ्यः साक्षाद्देवी नराकृतिः